अथ श्रीमद्भगवद्गीता अथ द्वादशोऽध्यायः भक्तियोगः। अर्जुन उवाच एवं सततयुक्ता ये भक्ताः स्वं पर्युपासते येषाप्यक्षरमव्यक्तं तेषां के योगवित्तमः। श्रीभगवानुवाच मय्यावेशा मनो ये मां नित्ययुक्त उपासते श्रद्धया पर्युपेतः ते मे युक्ततमा मतः। एत्वाक्षरं निर्देश्य अव्यक्तान् उपासते सर्वत्रागमचिन्त्यं च कूटस्थाक्षरं दुः सर्वत्र समबुद्धयः ये प्राप्नुवन्ति मामेव सर्वभूतैते रतः। क्लेशोऽधिकतरशेषम् अव्यक्तसक्तचेतसम् अव्यक्तः हि गतिदुःखं देहवद्भिराप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धाता मृत्युसंसारसागर भवान्नाशिरपत्त मय्यवेशितचेतसं मय्येव मनावस्था मयि बुद्धिं निवेशय निवशिष्यसि मय्येव अत रूपं मा संशयः। अत चित्तं समदातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामि चातुं धनञ्जय। अभ्यासेऽभ्यासमर्थोऽसि मत्कर्म परमो भव मत्तत्तविकर्माणि कुर्वन् सिद्धिं वाप्स्यसि। अतत्यज्ञ शक्नोषि कर्तुं मद्योगमाश्रितः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः। श्रेयो हि ज्ञानाभ्यासः ध्यानाद् विशिष्यते। ध्यान कर्म फलत्यागः त्यागः सिद्धिरनन्तरम् अन्वेष्य सर्वभूतानां मयिता करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टः सततं योगी यथात्मदृढनिश्चयः मय्यार्पितमनोबुद्धिः यो मद्भक्तः स मे प्रियः। यस्मान्नो विजते लोको लोकान्नो विजते यः अश्यामश्याभयोद्वेगैः मुक्तो यः स मे प्रियः। अनपेक्षः शुचिर्दक्षः उदासीनो गतव्यतः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः। यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभा परित्यागी भक्तिमान् प्रियो नरः। एतु शत्रौ च मित्रे च तथा मानापयोनः। शीघ्रसुखदुःखेषु समसङ्गविवर्जितः। तुल्यनिन्दस्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतशिरमतिः भक्तिमान् मे प्रियो नरः। एतु रम्यभूतमिदं
ब्रह्मविद्याय योगशास्त्रे श्रीकृष्णासुरसंवादे भक्तियोगो नाम द्वादशोऽध्यायः। ओम शांति शांति